भवत्प्रभावा विदुरा हि गोपाः तरुप्रपातादिकमत्र गोष्ठे अहेतुमुत्पातगदं विषण्य प्रयातुमन्यत्र मनो वितेनुः। तत्रोपनन्दाभिदगोपवर्योः जगौ भवत्प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं बृन्दावनन्नाम विराजतीति बृहद्वनं तत्कुलनन्दमुख्याः विदाय गोष्ठीनमतक्षणेन त्वधन्नित्यधननी निविष्टगरिष्ठयानानुगता विचेलुः। अनो मनोज्ञध्वनिधेनुपाली कुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायतमार्गदैर्ध्यं निरीक्ष्य बृन्दावनमीशनन्दप्रसून कुन्दप्रमुखद्रुमौघम् अमोदता शाद्वलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिमपुष्टशोभं नवाकनिर्व्यूढनिवासभेदेषु अशेषु गोपेषु सुखासितेषु वनश्रियं गोपकिशोरपालि विमिश्रितपर्यकुलोततास्त्वम् अरालमार्गागतनिर्मलापां वरालकूजाकृतनर्मलापां निरन्तरस्मेरसरोजवक्त्रं कलिन्दकन्यां समलोकयस्त्वं मयूरकेकाशतलोभनीयं मयूखमाला शबलं मणीनां विरिञ्चलोकास्पृशुमुच्चशृङ्गैः गिरिञ्च गोवर्धनमैक्षतास्त्वं समं ततो गोपकुमारकैस्त्वं समं ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यः कलिन्दजां रागवतीमिकैवामिवैकां तथा विदेस्मिन् विपिने पशौव्ये समत्सुको वत्सगणप्रचारे चरन् स रामोत कुमारकैस्त्वं समीरगेहाधिपपाहि रोगाते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।